नमस्कारः सर्वेभ्यः। आरम्भं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां सुप्रभातम्। आदौ कंठपाठः। कैमल भगिनी वा? सुप्रभातं। हरि ओम्। हरि ओम्। नमस्ते महोदय। ऋकारान्तक पुल्लिङ्गः पितृशब्दः। पिता पितरौ पितरः, हे पितः हे पितरौ हे पितरः, पितरं पितरौ पित्रान् पितॄन् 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 पित्रा पितृभ्यां पितृभिः, पित्रे पितृभ्यां पितृभ्यः, पितुः पितृभ्यां पितृभ्यः, पितुः पित्रोः पितॄणां, पितरि पित्रोः पितृषु। उत्तमम्। एवं अन्येषां शब्दानामपि भ्रातृ जामातृ एतेषां शब्दानां रूपाणि अपि एवं पिता शब्दवत् पितृशब्दवत् भवन्ति। अग्रे सुजाता भगिनी। ओकारान्तः उभयलिङ्गः। एकक्षणं भगिनी। ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः। माता मातरौ मातरः, श्रीमातः हे मातः हे मातरौ हे मातरः, मातरं मातरौ मातृः, मात्रा मातृभ्यां मातृभिः, मात्रे मातृभ्यां मातृभ्यः, मातुः मातृभ्यां मातृभ्यः, मातुः मात्रोः मातॄणां, मातरि मात्रोः मातृषु। उत्तमं, सम्यक्। एवं यदा वयं किं नमः इत्यादि उपयोगं कुर्मः तदा चतुर्थी विभक्तिः भवति इति तु ज्ञातवन्तः। तत्र श्रीमात्रे नमः इत्यादि रूपाणि भवन्ति, न तु श्रीमात्र्यै नमः। आकारान्त स्त्रीलिङ्गः मातृशब्दः न, मातृशब्दः ऋकारान्तः अस्ति, अतः चतुर्थी विभक्तौ मात्रे इति रूपं भवति। केचन तत्र एवं पठनकाले वा सहस्रनामावली सन्दर्भे वा दोषं वदन्ति, तादृशदोषान् वयं न कुर्मः इतः परम्। सो गौ शब्दः उभयलिङ्गः अस्ति। गो शब्दः तत्र स्त्रीलिङ्गे अपि समानरूपाणि पुल्लिङ्गे अपि समानरूपाणि भवन्ति। श्रीनिवास महोदय। राम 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 राम। ओकारान्तः उभयलिङ्गः पुल्लिङ्ग स्त्रीलिङ्ग गो शब्दः। गौः गावौ गावः, हे गौः हे गावौ हे गावः, गां गावौ गाः, गवा गोभ्यां गोभिः, गवे गोभ्यां गोभ्यः, गोः गोभ्यां गोभ्यः, गोः गवोः गवां, गवी गवोः गोषु। धन्यवादः महोदय। अत्र यदा वयं शब्दचालनं कुर्मः तदानीम् ओकारान्तः उभयलिङ्गः इत्यपि वक्तुं शक्यते, अथवा ओकारान्तः पुल्लिङ्गः गोशब्दः, अथवा ओकारान्तः स्त्रीलिङ्गः गोशब्दः।
एवं रूपेणापि वक्तुं शक्यते। तत्र उभयलिङ्गः इति कस्मिन् कस्मिन् लिङ्गे इति निर्देशार्थं तथा कोष्टके दत्तम्। अमृता भगिनी। नमस्ते। नमस्ते। अस्तु, पाठयामि, अनुवदतु। ची धातोः लट् लकार परस्मैपदरूपाणि ची धातोः लट् लकार परस्मैपदरूपाणि चिनोति चिनुतः चिन्वन्ति चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुथः चिनुथा चिनोसि चिनुतः चिनुत चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः। ची धातोः लृट् लकार परस्मैपदरूपाणि ची धातोः ऋट् लकार परस्मैपदरूपाणि चेष्यति चेष्यतः चेष्यन्ति चेष्यति चेष्यतः चेष्यन्ति चेष्यसि चेष्यथः चेष्यथ चेष्यसि चेष्यतः चेष्यत चेष्यामि चेष्यावः चेष्यामः। चेष्यामि चेष्यावः चेष्यामः। उत्तमम्, धन्यवादः भगिनी। धन्यवादः जी। माधवराजु महोदय। नमस्ते भगिनी। नमस्ते। ची धातोः लोट् लकार परस्मैपदरूपाणि ची धातोः लोट् लकार परस्मैपदरूपाणि चिनोतु चिनुतात् चिनुतां चिन्वन्तु चिनोतु चिनुतात् चिनुतां चिन्वन्तु चिनु चिनुतात् चिनुतं चिनुत चिनु चिनुतात् चिनुतं चिनुत चिनवानि चिनवाव चिनवाम चिनवाणि चिनवाव चिनवाम ची धातोः लङ्लकार आत्मनेपदरूपाणि ची धातोः लङ्लकार परस्मैपदरूपाणि क्षम्यतां, परस्मैपद सम्यक्। अचिनोत् अचिनुताम् अचिन्वन् अचिनुतो अचिनोत् अचिनो अचिनोत् अचिनुताम् अचिन्वम् अचिन्वन् अचिनोः अचिनुतम् अचिनुत अचिनोः अचिनुतम् अचिनुत अचिनवम् अचिनुव अचिन्व अचिनुम अचिन्म अचिनवम् अचिनुव अचिन्व अचिनुम अचिन्म। उत्तमं महोदय, धन्यवादाः। फणिराज महोदय। हरि ओम महोदय। हरि ओम्। ची धातोः लट् लकार आत्मनेपदरूपाणि ची धातोः लट् लकार आत्मनेपदरूपाणि चिनुते चिन्वाते चिन्वते चिनुते चिन्वाते चिन्वते चिनुषे चिन्वाथे चिनुध्वे चिनुषे चिन्वाथे चिनुध्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे। ची धातोः लृट् लकार आत्मनेपदरूपाणि ची धातोः लट् लकार आत्मनेपदरूपाणि लृट् लकार आत्मनेपदरूपाणि लट् लकार आत्मनेपदरूपाणि चेष्यते चेष्येते चेष्यन्ते चेष्यते चेष्यते क्षम्यतां महोदय। चेष्यते चेष्यते चेष्यन्ते चेष्यते चेष्येते चेष्यन्ते
चेष्यते चेष्येते चेष्यन्ते चेष्यसे चेष्येथे चेष्यध्वे चेष्यसे चेष्येथे चेष्यद्वे चेष्ये चेष्यावहे चेष्यामहे। चेष्ये चेष्यावहे चेष्यामहे। उत्तम। धन्यवाद। कृष्णकुमार महोदय। राम राम। राम राम राम। चीधातोः लोट्लकार आत्मनेपदरूपाणि ई धातोः लोट् लकार आत्मनेपदरूपाणि चिनुतां चिन्वातां चिन्वतां चिनुतां चिन्वातां चिन्वतां चिनुष्व चिन्वातां चिनुध्वं चिनुष्व चिन्वातां चिनुत्वं चिनवै चिनवावहै चिनवामहै। चिनवै चिनवावहै चिनवामहै। उत्तमम्। अग्रिमम्। महोदय श्रूयते खलु? कृष्णकुमार महोदय। अग्रिममपि कृष्णकुमार महोदय। अस्तु। स्वर्णा भगिनी। राम राम मैम। राम राम राम। चीधातोः लङ्लकार आत्मनेपदरूपाणि ची धातोः लङ्लकार आत्मनेपदरूपाणि चिनुतां चिन्वातां चिन्वतां चिनुतां चिन्वातां चिन्वतां चिनुष्व चिन्वातां चिनुध्वं चिनुष्व चिन्वातां चिनुध्वं चिनवै चिनवावहै चिनवामहै। चिनवै चिनवावहै चिनवामहै। उत्तमम्। सुभाषितानि। रञ्जनी भगिनी। अस्तु भगिनि। राम राम राम। राम राम राम। यदा किञ्चिज्ञोऽहं यदा किञ्चित् ज्ञोऽहं गज इव मदान्धः समभवम् गज इव मदान्तः समभवम् तदा सर्वज्ञोऽस्मि तदा सर्वज्ञोऽस्मि इत्यभवदवलिप्तम् इत्यभवतवलितम् अवलिप्तम् अवलिप्तं मम मनः मम मनः। यदा किञ्चित् किञ्चित् यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम् बुधजनसकाशादवगतम् बुधजनसकाशात् बुधजनसकाशात् अवगतम् अवगतम् तदा मूर्खोऽस्मीति तदा मूर्खोऽस्मीति ज्वर इव मदो मे ज्वर इव मदो मे व्यपगतः। व्यपगतः। सम्पूर्णां पङ्क्तिं पाठयामि वा? अस्तु अस्तु भगिनि। यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् यदा किञ्चित् ज्ञोऽहं गज इव मदान्तः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। तदा सर्वज्ञोऽस्मि sorry तदा सर्वज्ञोऽस्मीत्य how to speak this? तदा सर्वज्ञोऽस्मि सदा सर्वज्ञोऽस्मि इत्यभवदवलिप्तं मम मनः। इत्यभवदवलिप्तं मम मनः।
यदा किञ्चित् किञ्चित् यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम् बुधजनसकाशा तव तव गतम् बुधजनसकाशात् बुधजनसकाशात् अवगतम् अवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तदा मूर्खस्मीति ज्वर इव मधो मे व्यपगतः। उत्तमम्। यदा एवं मन्दं मन्दं पठामः अभ्यासः भवति, क्लेशः मास्तु। अत्र यदि किम् इफ् यु अब्सर्व् हियर् सम् सन्धि रिलेटेड् वर्ड्स् आर् देर्। अस्मि इति मूर्खोऽस्मि इति, अस्मीत्यभवत्, एवं तत्र तत्र द्रष्टुं शक्नुवन्ति। उदाहरणं दर्शितवती। एवं भवद्भिः अपि अन्यत्र मद अन्धः मदान्धः एवं उदाहरणानि अवलोकयन्तु। एना भगिनी। नमस्ते। नमस्ते। विपदि धैर्यमथाभ्युदये क्षमा। विपदि धैर्यमथाभ्युदये क्षमा। विपदि धैर्यमथाभ्युदये क्षमा। सदसि वाक्पटुता युधि विक्रमः। सदसि वाक्पटुता युधि विक्रमः। सदसि वाक्पटुता युधि विक्रमः। यशसि चारुरुचि यशसि चाभिरुचिर्व्यसनं श्रुतम्। यशसि चाभिरुचिर्व्यसनं श्रुतौ। यशसि चाभिरुचिर्व्यसनं श्रुतौ। प्रकृतिसिद्धमिदं हि महात्मनाम्। प्रकृतिसिद्धमिदं हि महात्मनम्। प्रकृतिसिद्धमिदं हि महात्मनम्। महात्मनाम्। सम्यक्। प्रियदर्शिनी भगिनी, ये वक्तुम् इच्छन्ति कृपया हस्तम् उत्तोलयन्तु। प्लीज रेज योर हैंड। नमस्ते। नमस्ते। रत्नैर्महाब्धेः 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 तुतुषुर्न देवाः। तुतुषुर्न देवाः। तुतुषुर्न देवाः। न भेजिरे न भेजिरे। न भेजिरे। भीमविषेण भीतिम्। भीमविषेण भीतिम्। भीमविषेण भीतिम्। सुधां विना सुधां विना। सुधां विना। न प्रययुर्विरामम्। न प्रययुर्विरामम्। न प्रययुर्विरामम्। न निश्चितार्थात्। न निश्चितार्थात्। न निश्चितार्थात्। विरमन्ति धीराः। विरमन्ति धीराः। विरमन्ति धीराः। सम्पूर्णां पङ्क्तिं पाठयामि, एकवारमेव पर्याप्तं भगिनि। रत्नैर्महाब्धेस्तुतुषुर्न देवाः। रत्नैर्महाब्धेस्तुतुषुर्न देवाः। न भेजिरे भीमविषेण भीतिम्। न भेजिरे भीमविषेण भीतिम्। सुधां विना न प्रययुर्विरामम्। सुधां विना न प्रययुर्विरामम्।
न निश्चितार्थाद्विरमन्ति धीराः। न निश्चितार्थात् विरमन्ति धीराः। उत्तमम्। धन्यवादः। छाया भगिनी। हरि ओम्। हरि ओम्। पापान्निवारयति यो जयते हिताय। पापान्निवारयति यो जयते हिताय। पापान्निवारयति यो जयते हिताय। गुह्यं निगूहति गुणान् प्रकटीकरोति। गुह्यं निगूहति गुणान् प्रकटीकरोति। गुह्यं निगूहति गुणान् प्रकटीकरोति। आपद्गतं च न जहाति ददाति काले। आपद्गतं च न जहाति ददाति काले। आपद्गतं च न जहाति ददाति काले। सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। उत्तमं भगिनी। मणिकन्दन् महोदय। नमस्ते। नमस्ते। लभेत सिकतासु लभेत सिकतासु लभेत सिकतासु तैलमपि यत्नतः पीडयन्। तैलमपि यत्तन्द पिडयेन् तैलमपि यत्नतः यत्रतः पीडयेन्। एकक्षणम्। तैलमपि यत्नतः पीडयन्। तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु पिबेच मृगतृष्णिकासु सलिलं पिपासार्दितः। सलिलं पिबसार्दितः सलिलं पिपासार्दितः। कदाचिदपि पर्यटन् शशविषाणमासादयेत्। शशविषाणमासादयेत् न तु प्रतिनिविष्ट मूर्खजनचित्तमाराधयेत्। मूर्खजनचित्तमाराधयेत्। अस्तु, अहम् एकवारं युगपत् पठामि, एकवारं शृण्वन्तु। अग्रिमपर्यायेषु अस्य कथं सम्पूर्ण उच्चारणम् इति पठामः। लभेत सिकतासु तैलमपि यत्नतः पीडयन्। पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः। कदाचिदपि पर्यटन् शशविषाणमासादयेत्। न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत्। अत्र अन्तिमपङ्क्तिः बहु दीर्घा इति भासते चेत्
न तु प्रतिनिविष्टमूर्खजनचित्तम् आराधयेत् इति अभ्यासं कर्तुं शक्नुमः। अग्रे सन्धिः एतत् सर्वं जानन्ति। अत्र अस्माभिः किं किं पठितम् एतावता इति अत्र आवलिः दत्ता अस्ति। अस्य विषये अस्य वर्गस्य अन्ते एकवारं रिविजन् इव कुर्मः। अद्य किं पूर्वरूपसन्धिः, पररूपसन्धिः, प्रकृतिभावः इति एतेषां विषये ज्ञास्यामः। तत्र पूर्वं अत्र अयादिसन्धौ कश्चन क्लेशः आसीत्। हरये इत्यत्र रूपं कथमिति तदेकवारं ऐ विल् क्लारिफै दट्। सो असवर्णस्वरः इति मया पूर्वम् उक्तं पाठकाले, परन्तु तत्र असवर्णस्वरः नास्ति, परवर्णे स्वरः एव भवितुम् अर्हति। अतः हरे इति किं सम्बोधना, ये इति तत्र किं स्वरः भवति, अतः हरये इति रूपं सिद्ध्यति। अधुना पूर्वरूपसन्धिः। पूर्वरूपसन्धेः नियमः कः? किं पूर्ववर्णे भवेत्, परवर्णे किं भवेत् इति पश्यामः। पदान्ते अत्र कोष्टकं पश्यन्ति चेत् पदान्ते एक वर्णः अथवा ओ इति वर्णः अन्ते भवेत्। परवर्णे अ इति वर्णः भवेत्। यदा एवं भवति तदानीं तस्य पूर्वरूपम् इत्युक्ते अत्र एकारः अस्ति, पदान्ते एकारः अस्ति। तदा यदा एकारः भवति तदा एकारः एव आदेशः भवति। ओकारः यदा भवति ओकारः एव आदेशः भवति। पुनः एकवारं सूचयामि। अत्र उदाहरणद्वारा पश्यामः। समर्थो असि इति उदाहरणम् अस्ति। अत्र यदा विभागं कुर्मः, when we split the word, तदानीं in पूर्ववर्ण we get okara and paravarna we get akara. So ओकारस्य स्थाने पूर्ववर्णः एव आदेशरूपेण आगच्छति। पूर्ववर्णः कः अस्ति? ओकारः अस्ति। तदानीम् अत्रापि पूर्वपरयोः स्थाने, केवलं पूर्ववर्णस्य एतद् न, पूर्वपरयोः स्थाने ओकारः आदेशः भवति। तदानीं समर्थोसि इति रूपं प्राप्नुमः। अत्र भवन्तः दृष्टवन्तः स्युः अवग्रहचिह्नम् इति किञ्चित् अस्ति। किञ्चित् तत्र पूर्वं दृष्टं स्यात्। अत्र अवग्रहः इति उच्यते। एतत् सिम्बाल् यद् दृश्यते सः अवग्रहः इति उच्यते। कदाचित् अत्र पूर्वरूपसन्धिः जाता इति दर्शयितुम् एतं चिह्नम् उपयोगं कुर्मः। एतत् चिह्नम् अवग्रहः इति अस्य चिह्नस्य किं व्यवहारः। अतः अत्र स्थापनीयमित्येव नियमः नास्ति। स्थापनेन अत्र पूर्वरूपसन्धिः जाता इत्यपि वयं ज्ञातुं शक्नुमः। पुनः एकवारं कोष्टकाधारेण पश्यामः। पूर्ववर्णे पदान्ते एकारः अथवा ओकारः भवेत्, परवर्णे अकारः भवेत्। यदा एवं पूर्वपरयोः स्थाने वर्णाः भवन्ति तदानीं पूर्वपरवर्णयोः स्थाने पूर्वरूपस्य आदेशः भवति। एकारः अस्ति चेत् एकारः, ओकारः पदान्ते अस्ति चेत् ओकारः, एवं भवति। अन्यानि उदाहरणानि पश्यामः। अत्र इदानीं किं हरये इत्यादि वयं दृष्टवन्तः। सन्धिः अपि भवितुं शक्यते खलु इति चेत् अयम् अयादिसन्धेः अपवादः इति उच्यते। अपवादः नाम sometimes it overrules the ayadisandhi.
कथमिति अग्रिमेषु पश्यामः। तत्र इम्पोर्टेण्ट् किं रूल् किम् अस्ति इति। इदानीं मया पूर्वम् उक्तम् अवग्रहचिह्नं वयं पूर्वरूपसन्धिं सूचयितुं to mention पूर्वरूपसन्धि we will use this avagraha chinha, but in some texts we see the avagraha chinha is used for savarna dirgha also. For example, here you can see the example here, devatatma. So devata atma, it is savarna dirgha sandhi, but in some texts they are using they have used avagraha chinha for savarna dirgha also. So when you see avagraha chinha, so please first you split the words and identify the sandhi, one thing. So avagraha chihnam sthapaniyameva va iti chet तथा नियमः नास्ति. The avagraha chinha is not mandatory to mention the purva rupa. So the examples you can see, samarthosi, one is with the avagraha chinha and another one is without avagraha chinha. So kimartham avagraha chihnasya upayogah iti chet अस्माकं ज्ञानार्थं सुलभरूपेण अवगमनार्थं वयं किम् अवग्रहचिह्नस्य उपयोगं कुर्मः. केवलम् अत्र पूर्वरूपे उपयोगं कुर्मः, सवर्णदीर्घसन्धौ तु न कुर्मः. इदानीं ते अत्र इति उदाहरणम् अस्ति. सो पदान्ते एकारः अस्ति, परवर्णे अकारः अस्ति, तदानीम् एकार अकारयोः स्थाने पूर्वरूपं किमासीत्? एकारः. सः आदेशः भवति एकारः. तेत्र इति रूपं सिद्ध्यति अत्र. एवं रामो अपि, Ramo is Puravarna, the Okara is in Padanta and Akara is in Paravarna. So Okara and Akara, the both Varnas takes place Okara, the Adesha will be Okara. So the final form will be Ramopi. Atra avagraha chihnam vinapi लेखितुं वयं शक्नुमः. सो बालको अस्ति, ओकारस्य स्थाने ओकार अकारयोः स्थाने ओकारः आदेशः भवति, तदानीं बालकोस्ति इति रूपं भवति. अत्र यदा वयम् उच्चारणं कुर्मः, एवं यदा अस्ति विभागं तु बालक को अस्ति इति विभागं कुर्मः. उच्चारण संदर्भे अपि बालकोस्ति इति ओकारम् उच्चारणं सम्यक् कुर्मः. वने अस्मिन् एकारः अस्ति, पदान्ते एकारः, परवर्णे अकारः अस्ति. एकार अकारयोः स्थाने एकारः आदेशः भवति. एकारः पूर्व वर्णस्य वर्णः अस्ति, अतः एकारः आदेशः भवति. वनेस्मिन्, वनेस्मिन् इत्येव उच्चारणीयं, न तु वने अस्मिन्. वने अस्मिन् इति पदविभागः भवति, सन्धिविच्छेदः भवति. को अपि, ओकारः अस्ति पूर्ववर्णे, परवर्णे अकारः अस्ति. ओकार अकार ओकारस्य स्थाने पूर्ववर्णस्य आदेशः भवति, तदानीं कोपि इति रूपं भवति. सो अवदत्, अत्रापि ओकारः पदान्ते अस्ति, रूपं सोवदत्, सोब्रवीत्, सो अगमत्, सो अगच्छत् इति, यत्र सो गच्छत् इति
एवं रूपाणि भवन्ति। यदा लङ्लकारं लङ्लकारस्य प्रथमापुरुष एकवचन रूपेणापि वयम् अत्र सन्धिं कर्तुं शक्नुमः। सो द सेकेंड विल बी पररूपसन्धिः। पररूपसन्धिः अत्र कः नियमः इति चेत् पूर्ववर्णे उपसर्गान्तः भवेत्। उपसर्गान् वयं ज्ञातवन्तः पूर्वम्। उपसर्गान्तः भवेत्, तत्रापि अवर्णान्तात् उपसर्गात्। अवर्णः इत्युक्ते प्र इत्यत्र अकारः अन्ते अस्ति, उप इत्यत्र अकारः अन्ते अस्ति, पर अनु इत्यादिषु अकारः अन्ते नास्ति। अतः अवर्णान्तात् उपसर्गात्, अवर्णान्तः उपसर्गः भवेत् पूर्ववर्णे। एंड परवर्ण ए अथवा ओकारादि धातुः भवेत्। एकारादिः अथवा ओकारादि धातुः भवेत्। यदा एवं भवति तदा पूर्वपरयोः स्थाने एकारः आदेशः भवति अथवा ओकारः आदेशः भवति क्रमेण। उदाहरणं पश्यामः। प्र इति अवर्णान्तः उपसर्गः। So when we split the word pra, p, r, a, so this is called avarnanta. And age iti dhatuhu, so that is eja, ekaradi dhatu. Ejate, ekara is there in paravarna. पूर्वपरयोः स्थाने एकारः आदेशः भवति। एकारः आदेशः भवति, तदानीं प्रेजते इति रूपं भवति। पुनः एकवारं पश्यामः। सो इन पूर्ववर्ण उपसर्ग अवर्णान्तात् उपसर्ग, avarnanta upasarga should be there, and in paravarna ekaradi or okaradi dhatu. When this conditions comes, then ekara will be adesha for ekaradi dhatu and okara will be adesha for okaradi dhatu. Tatrapi idanim बहु न्यूनानि उदाहरणानि प्राप्यन्ते, यतोहि कदाचित् अन्यसन्धेः अपि एधधातोः एकारादि धातुषु एधते इत्यादि धातुषु तत्र भिन्ना प्रक्रिया भवति। अतः sometimes it may change the rule according to the dhatu. So that we will study in the higher level. Currently we will know these examples. Upa oshati, oshadha dhatu. Upa is avarnanta upasarga. So u, p, a. So this is avarnanta upasarga. Okaradi dhatu. So in the purva parayoho sthane okara will be adesha. So uposhati is an example for pararupa sandhi. Purvarupam iti asti va? Pararupa sandhi. And upa ejate. So upa is also avarnanta upasarga. Avarnantat upasargat. So ejate is ekaradi dhatu. एकारादि धातुः. सो तत्र किं भवति? अकार एकारयोः स्थाने एकारः आदेशः भवति, तदानीं उपेजते इति रूपं भवति। एकक्षणम्। अग्रिमं
प्रकृतिभावः प्रकृतिभावः नाम कः इति अस्माभिः आदौ ज्ञातव्यम्। तत्र सन्धेः निमित्तम् अस्ति चेदपि सन्धिः न भवति, सः प्रकृतिभावः इति उच्यते। So there are some examples. When we see the examples, then we get to know that. So prakriti-bhavah kada bhavati? Sandhi nimitte satyapi sandhi karyasya abhavah yada bhavati saha prakriti-bhavah iti uchyate. So atra kim bhavati? Sandhi karyam na bhavati. अतः यथा रूपं यथा वयं विभागं कुर्मः तथैव रूपं तिष्ठति। एकम् उदाहरणं पश्यामः। सन्धिकार्यं भवति चेदेव आदेशः वा आगमः वा लोपः वा भवितुम् अर्हति। यदा सन्धिः न भवति तदानीं तत्तत् यथा वर्ण पदं भवति तथैव भवति। Let us see one example also. So the rule is, when the purva varna, the padanta will be ends with akara, a, e, u, ru, r are present in purva varna and in para varna rikara, then the dirghar some rule has to take place there. So ru asti chet savarna dirgha sandhi bhavet, अथवा अकारः ऋकारः अस्ति चेत् गुणः वा भवेत्। एवं कश्चन सन्धिनियमः अत्र अप्लै भवेत्, परन्तु तथा यदा प्रकृतिभावः भवति तदा तत्र रूपे व्यत्यासः न भवति। उदाहरणं पश्यामः। राजा ऋषिः इति अस्ति। अत्र आकारः अन्ते अस्ति, ऋकारः परवर्णस्य आदौ अस्ति। यदा प्रकृतिभावः इति स्वीकुर्मः तदानीम् आकारस्य स्थाने आकारः एव भवति, पुनः तस्य परिवर्तनं न भवति। इत्युक्ते आकारः अस्ति इति कारणेन अर् इत्यादि आदेशः वा इति न भवति, परन्तु ह्रस्वः भवति। तदा राज ऋषिः इति रूपं भवति। एवं महा ऋषिः, दीर्घः अस्ति चेत् तस्य ह्रस्वः भवति, तदा महर्षिः इति रूपं भवति। पुनः एकवारं पश्यामः। पदान्त in Purvavarna, when these letters are present in Purvavarna and the Paravarna will start from Rikara, then there is no change of any adesha or lopa agama. So the Purvavarna, if it is dirgha a, e, u, then it will become hrasva and the same form will be we will get the final form. अत्र कानिचन उदाहरणानि पश्यामः। वसन्त ऋतुः, एतत् पूर्वम् अस्माभिः पठितं। वसन्तर्तुः इति रूपं भवति। But when prakriti bhava happens, then vasanta rutuhu, the form there is no change in the rupa. Even in guru ऋणम्, अत्रापि उकारः अस्ति, ऋकारः अस्ति. So the form will be same in prakriti bhava. ऐश्वर्य ऋद्धिः, अकारः ऋकारः अस्ति,
form will be same. And here, if you observe Pitru Rinam, so Savarna Dirgha Sandhi can apply here. Parantu, we are when Prakriti Bhava happens, then the form will be same, no change in the form. So all these examples from Vasanta Rituhu and Parama Rishihi, those are there Guna Sandhi can happen. But in Prakriti Bhava, when we do Prakriti Bhava, then Guna Sandhi does not take place there. And here in Pitrurinam and Matrurinam, Savarna Dirgha Sandhi can take place here. But here, because of Prakriti Bhava, the form will be like Pitrurinam, Matrurinam, not like Pitrunam, Matrunam. So Prakriti Bhava is optionally, it happens. Asya Vishaye Prakriti Bhava Punaha Pararupa Sandhehe Bahavaha Niyamaha Santi Parantu Asmin Stare Etavad Amshaha Alam Iti Bhati. So in Prakriti Bhava, if you observe here, so Vartate we have learnt. Vartate dhatu. Dhatu vritu dhatoho vartate vartete vartante. The Prathama Purusha Ekavachana form is vartate. But here in the sentence, the ekara is not seen. So if vartate iti, if the words are like vartate iti, then ayadi sandhi can happen in all these examples. Shobhate iti or tasmai imam balakau agatau. These are all examples for ayadi sandhi also. Here ayadi sandhi has taken place, but after ayadi sandhi, so we have learned that for ayadi sandhi, ayu, avu, I, av. These will be the adesha. But here in the examples, the yu and vu are not seen. So after ayadi sandhi, the yu and vu are obliterated here. So tarihi, after that, can we do sandhi? So for example, balaka agatau. So Savarna Dirgha Sandhi rule we can apply here. But after yu and vu, when it becomes obliterated, after that we cannot apply any sandhi here. So the form will be balaka agatau. This is in the textbook, maybe 10th lesson. In the 10th or 11th lesson, this is mentioned. You can refer to the textbooks, textbook also. So after ayadi sandhi, if yu and v are obliterated, then we cannot do any other sandhi. This we have to know. So पुनः इदानीं स्वरसन्धिः यावान् भागः अस्माकं पाठ्यक्रमे आसीत् सः भागः समापितः ज्ञातः अस्माभिः अतः तस्य एकवारं पुनरावर्तनं. Let us do revision. So first we have learnt Savarna Dirgha Sandhi. What is the rule of Savarna Dirgha Sandhi? So akara akvarna should be in the Purva Varna. Akvarna means, if you remember the Maheshwara Sutra, I un rilrik. So a, I, u, r, l. These are the akvarnas. Achi pare. So for akvarna, the similar word should be in paravarna as paravarna.
So for akara, akara or akara, ikara or ee, the similar word should be in paravarna. Then the dirgha of the varna will be adesha. So for a or a, e, u, ru, these will be the adesha. Example for akara, vidya alayah, karya alayah, mahi ishah, mahishah, mahi indraha, mahindraha. Ukara, guru upadeshaha, gurupadeshaha, matru rinam, matrunam. So these are the examples for Savarna Dirgha Sandhi. So next we learn Guna Sandhi. Guna Sandhi, what is the rule? So akara or akara should be in Purva Varna. In Paravarna, e, u, r. These should be in Paravarna. So in the Purva Paravarna yoho sthane, for ikara, ekara will be adesha. So Purva Parayoho sthane, a, o, ar, al. These will be adesha for respectively. For ikara, ekara, ukara, okara, like that. So examples, maha ishaha, maheshaha, surya udayaha, suryodayaha, raja rishihi, rajarshihi. So in Prakriti Bhava we have learned that raja rishihi, the same form will be no change. We got to know that there is no change in Prakriti Bhava. But here when Guna Sandhi applies, then the final form will be Rajarshihi. Ar will be Adesha for Purva Parayoho sthane. And Tavalkaraha for L. Example. So next, Vriddhi Sandhi. So Vriddhi Varnauke, A and I and Au are the Vriddhi Varnas. So in Purva Varna, Akara or Akara should be there. And in Paravarna, A, I, O, Au. When these letters are present in Paravarna, then Purva Paravarna yoho sthane, I and Au will be Adesha respectively. For example, Eka, Ekam, Ekaikam, Eka, Akara is there, Ekam, so the Paravarna is Ekara, so I will be Adesha, Ekaikam. Vana Oshadhihi, Vanaushadhihi. These examples we have seen. So next, Yan Sandhi. So Yan Sandhi in Purva Varna, Ik Varna should be in Purva Varna. Ik Varnas are E, U, Ril, Ru. These are known as Ik Varnas. And in Paravarna, any Asavarna Swara, not Savarna, Asavarna Swara means not similar word, dissimilar letter should be in Paravarna. Then for Ikara, U will be Adesha, Ukara, V, Rikara, R. For L, L will be Adesha. So example for Ikara, Prati Ekam. So Prati Ikara is in Purva Varna, Asavarna Swara. Ekara is Asavarna Swara. So in the Ikara, U will be Adesha. Pratyekam. Pratyekam. And for Ukara, Madhu Arihi. Madhvarihi. Madhu Arihi. Madhvarihi. For Rikara,
So matru archanam, matrarchanam. So asavarna swara is there. So matrarchanam. Like that, end sandhi examples we have learned. And ayadi sandhi. So ayadi sandhi, echo yavayavaha is the sutra formula for ayadi sandhi. So age varnaha, a o I ouch, these are known as H varnaha, a o I ouch, the according to Maheshwara Sutra, a o I ouch. When these H varnas are in Purva Varna and in Para Varna, the swara should be there. Any swara, not like Asavarna swara, not like any swara can be in Para Varna. Then Ay, I, Avu, Av, these will be Adesha. So example, Balake Iha for Ekara, Balike Iha, Balika Iha, Balikayu, it will happen like that. Balikayai, Balikayiha iti rupam bhavati. So for Okara, Aukara, Balakau Agatau, Balakavagatau. So Av will be Adesha. Like that we have learned other examples also. So Purva Rupa. Padante Ekara or Okara should be there in Purva Varna, and in Para Varna Akara should be there. So Purva Varna will be Adesha here. So A, for if it is Ekara in Padanta, then Ekara will be Adesha. If it is Okara, then O will be Adesha. So if you heard Chidananda Rupa Shivoham Shivoham in Atma Shatkam, so Shivoham, Shivo Aham, if you split the word Shivo Aham, then Shivoham. This is an example for Purva Rupa Sandhi also. Purva Rupa Sandhi, for Purva Rupa Sandhi, we will use Avagraha Chinnam, but it is not compulsory. By using Avagraha Chinnam, we can identify the Sandhi also. Some places, the Avagraha Chinna is used for Savarna Dirgha Sandhi also. So when we split the word, we should be careful. So next, Pararupa Sandhi. So in Purva Varna, the Avarnanta Upasarga should be there. Pra, Upa, like that. And in Paravarna, Ekaradi or Okaradi Dhatu should be there. And for the respectively, A and O will be Adesha. Prejate, Uposhati. So here, so many rules are there. Currently, we will know only this much. And Prakriti Bhava. When Prakriti Bhava happens, somewhere the final form will be same as the when we split the word, it will be same. If Dirgha Varna is in Padanta, Dirgha is there. For example, A, I, U, Ru. So the Dirgha will become Hraswa, and later it will become final form as, for example, Raja Rishihi. So Raja Akara is in Purva Varna and Rishihi Paravarna Rikara is there. So the Akara will become Hraswa Akara, Raja Rishihi. So the Guna Sandhi does not happen here. That's why Raja Rishihi. There is no change in the form. So in Prakriti Bhava,
there are some other rules are also there. Maybe 5 or 6 rules are there. When the dvivachananta will be in purva varna, then there is no change in the form, like that. Some of the examples, some of the rules are there, but currently let us know this much only. So also when ayadi sandhi happens, after ayadi sandhi, when u and o will be deleted, and after that it will not take any sandhi rules, any other sandhi rules does not happen there. So अद्यास्माभिः किं किं पठितं? ऋकारान्तशब्दाः, पुनः ऋकारान्तशब्दे ओकारान्तशब्दः, ची धातोः रूपाणि, and पूर्व रूप पररूप प्रकृतिभाव sandhi, and revision of all sandhis. So next Friday Saraswati Puja will be there, so there is no class on Friday. Next class will be as usual 6:30, Wednesday 6:30 AM. So in this class we will do example exercises based on Visheshya Visheshana and Sandhi. So I will try to upload the exercise questions before Friday or Saturday. You can work in Sunday or other days, and we will discuss the answers on Wednesday. So Graha Karyam, please add one more thing, learn Visheshya Visheshana and or revise Visheshya Visheshana and Sandhi rules. So any questions? So whoever wants to chant here the shabdas or practice, please raise your hand, then only I can ask you. Yes, for Raja, Rishihi, Gunasandhi also we can do, but when Prakriti Bhava happens, after that we cannot do any other sandhi. So that we should know. So how do we know when to use Prakriti or Gunasandhi? So usually in the text, if you see Rajarshihi will be there. So we have to identify that. The exercise questions will be uploaded in today's class section, maybe Friday or Saturday. So there is the PDF will be available. There is no link for exercise questions. So Oshati, we have learned some new dhatu. Oshati. So the dhatu meaning is to burn. Saha hastam oshati, like that. So have you anyone see the ashtadhyayi.com? There you can, just a minute, I will show you. ashtadhyayi.com iti ekam website asti. तस्य उपयोगः कथं करणीयः इति एकवारं दर्शयामि. अत्र भवन्तः धातुरूपाणि शब्दरूपाणि अपि ज्ञातुम् अर्हन्ति. सो ashtadhyayi.com इति यदा क्लिक् कुर्वन्ति, then you will get no सूत्रपाठः, धातुपाठः, शब्दपाठः, कोशान्वेषः, like that. You will see some options. If you go to dhatu patha, click on dhatu patha. The filter is also there. So now we want Oshati. You can type in English also, but the spelling should be properly.
सो ओषति इति यदा टङ्कणं करोमि तदा एवं उषु धातुः टु बर्न् इति भवति। अत्र यदि when you click you will get the forms here. ओषति. So if you पठति एकवारं पठति. So while typing English also we should be carefully we should type pathati is there. You will get all the forms here like that. In where Shabda Patha also you have filter option is there. If you see here Sutra Patha, Shabda Patha, Dhatu Patha, go to Shabda Patha and Akaranta Pullinga is there. All the forms are there. How to filter means add filter and just select Ajanta or whatever. Linga is also there. So today we have learnt Okaranta and Rikaranta Shabda. I will try Okaranta. So I will select all Pullinga, Strilinga and Napumsakalinga. Just those here you can see the result. 6 Shabdas are here. Click there. So you will get the Shabda list of Shabdas. After that you can go to the respective Shabda and you can learn the Shabdas like that. Yes, there is a difference between Savarna and Asavarna. Savarna means the similar letter. So for the Dirgha of the Akara will be similar for Akara. So are Savarnas. And E. For and E both are Asavarnas. So the difference is there. So somebody wants to do Guru Dakshina on the auspicious occasion of Vijayadashami. So you can go to vyoma.org and donor page will be available there. Otherwise, just send the mail to Sanskrit from home.in. There you will receive the link also. Though so exercise questions will not posted in WhatsApp group. That will be uploaded in the course page in the curriculum only. So for Ramo, Balako in the Purva Rupa Sandhi. So Ramo is the Vibhakti form. Someone is asking here. So before Ramaha, there are so many steps are there. So there Ramo is also before we get the Prathama form. There Ramo is also one form is there, but that is not Vibhakti form. For to explain or to divide means to split the word, we will select Ramu like that. WhatsApp link preshitam asti khalu. Anyway, today also I will the WhatsApp link in the PDF. It is available in the PDF of one of the class. You can. It is not activated. It is available, Mahodaya. Krishna Kumar Mahodaya, you can just call to the support number and check with them, Mahodaya. They will add you there. Ashtadhyayi screen share kritam asit khalu. Okay, anyway, we'll discuss that in next. You can discuss that in next class also. Ram Ram Ram. So there is no class on Friday. Please practice Visheshana, Vishesha Visheshana and Sandhis. So Wednesday will be an exercise class. Let us practice for that. Dhanyavadaha. Ram Ram Ram. Sarvesham Navaratrotsavasya Hardaha Shubhashayaha. Punarmilam.